श्री गुरुभ्यो नमः। श्री वेंकटेश अष्टकम्। वेंकटेशो वासुदेवः प्रत्युम्नो मित विक्रमः संकर्षणो निरुद्धश्च शेषाद्रीपतिरेव च जनार्दनः पद्मनाभो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपतिः कृष्णः केशवो गरुड़ध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुंडरीकाक्षः सर्वदेवस्तुतो हरिः श्रीनृसिंहो महासिंहः सूत्राकारः पुरातनः रमानातो महीभर्ता भूधरः पुरुषोत्तमः चोलपुत्र प्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरिवासः श्रीनिवास श्रियः पतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकालेयः पटेन्नित्यं पापं तस्य न विद्यते राजद्वारे पटे दोरे संग्रामे रिपुसंकटे भूतसर्पपिशाचादी भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तत्तत् प्राप्नोत्य संशयः ऐश्वर्यं राजसम्मानं भुक्तिमुक्तिफलप्रदं विष्णो लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकम् मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणी तीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे वेङ्कटगिरिमाहात्म्ये श्रीवेङ्कटेश अष्टकम्।